श्री गुरुभ्यो नमः। महाभाष्यं पस्पशाह्निकं तत्र चत्वारि इति प्रतीकविवरणवेलायां द्वितीयः मन्त्रः इतः पूर्वं व्याख्यातः। अपर आह चत्वारि वाक्परिमितापदानि तानि विदुर्ब्राह्मणा ये मनीषिणः इति। एवञ्च तानि ये मनीषिणः ब्राह्मणाः ते एव तानि विदुः इति अस्ति। तत्र तानि इति बहुवचनमस्ति। एवञ्च चतुर्विधाम् अपि वाचं कः जानाति इत्युक्ते मनीषिणः एव जानन्ति। मनीषिणः इति अत्र वैयाकरणाः अभिप्रेताः। अतः अनेनापि मन्त्रेण वैयाकरणानां प्राशस्त्यं वर्णितम्। एवञ्च चतुर्विधानाम् अपि वाचां ज्ञानं यदि आवश्यकम् इत्युक्ते नामाख्यात उपसर्गाख्य वैशिष्ट्य विशिष्टत्वेन वाक् ज्ञानं यदि आवश्यकम् अथवा परा पश्यन्ति मध्यमा वैखरी इति एतादृश चातुर्विध्य विशिष्टत्वेन वाक् ज्ञानं यदि आवश्यकं तर्हि व्याकरणम् अध्येयम्। तादृश वैयाकरणानां प्रशंसा अत्र कृता इति एतद् माध्यमेन व्याकरणाध्ययनस्य फलं तावत् वर्णितम्। व्याकरणाध्ययनेन एतादृश प्राशस्त्यप्राप्तिः भवेत् इति अस्माभिः अत्र ज्ञेयम्। तदनन्तरम् उतत्वः इति एकं गृहीतम्। उतत्वः सम्पूर्णमन्त्रः एवमस्ति। उतत्वः पश्यन् न ददर्श वाचम् उतत्वः शृण्वन् न शृणोति येनाम् उतो त्वस्मै तन्वं विसस्रे जायेव पत्य उशती सुवासाः। इत्युक्ते यः अवैयाकरणः व्याकरणं नाधीतवान् सः वाचः स्वरूपं द्रष्टुम् अतीव प्रयत्नं करोति, परन्तु वाचः स्वरूपं वाक्स्वरूपं सः न पश्यति न जानाति। सम्पूर्णतया वाचं श्रोतुं सः यतते, तथापि वाचः स्वरूपं न शृणोति सः। एवञ्च बहु प्रयत्नं कृत्वापि यः व्याकरणं नाधीतवान् परन्तु बहु प्रयत्नं करोति तस्मै तावत् वाक् स्वरूपं न प्रकाशते। वाक् स्वस्य स्वरूपं न प्रकाशयति। परन्तु यः वैयाकरणः अस्ति तं प्रति तस्मै वाक् स्वयम् आगत्य स्वस्य स्वरूपं विवृणोति। मम स्वरूपम् एतदेव, एतत् पश्य, मम वैशिष्ट्यम् एतदेव, एतत् शृणु इति स्वयमेव आगत्य प्रदर्शयति, दर्शयति, श्रावयति च। आत्मानं प्रदर्शयति, आत्मानं श्रावयति च सा वाक्। कस्मै? यः व्याकरणवित्, व्याकरणविदे एव एवं करोति, अवैयाकरणाय एवं न करोति इति अयमेव विषयः अनेन मन्त्रेण प्रतिपाद्यते इति वदति भाष्यकारः। उतत्वः पश्यन् न ददर्श वाचम् अपि खलु एकः पश्यन् न पश्यति। व्याकरणं नाधीतवान् परन्तु सर्वमपि ग्रन्थम् अधीतवान्, तथापि शब्दस्य स्वरूपज्ञानं तस्य न भवति। अपि खलु एकः पश्यन्नपि न पश्यति। अपि खलु एकः उतत्वः नाम अपि खल्वेकः शृण्वन्नपि न शृणोति येनाम्। एतत् सर्वं कस्य विषये? अविद्वांसम् आह अर्धम् इत्युक्ते मन्त्रस्य पूर्वभागः अर्धभागः पूर्वार्धं कं प्रति वदति? अविद्वांसं प्रति वदति। अविद्वांसम् आह अर्धम् इति। तदनन्तरं तावत् उत्तरार्धं किं वदति? कस्य विषये वदति इत्युक्ते वैयाकरणविषये। उतो तु अस्मै तन्वं विसस्रे इत्युक्ते यथा वा काचन पत्नी ऋतुसमये स्वस्य शरीरं केवलं
स्वस्य पतिं प्रत्येव प्रदर्शयति, अन्यं प्रति न प्रदर्शयति, पत्ये एव प्रदर्शयति, अन्यस्मै न प्रदर्शयति, तद्वत् इयं वाक् वैयाकरणाय एव आत्मस्वरूपं प्रदर्शयति। उतो तु अस्मै तन्वं विसस्रे, तनुं विवृणुते, स्वस्य तनुं नाम स्वस्य स्वरूपं विवृणुते। जायेव पत्ये उशती सुवासाः, प्रथमम् उशती तदनन्तरं सुवासाः। तादृश जाया किं करोति? पत्ये तन्वं विसस्रे, तद्यथा जाया इव पत्ये कामयमाना पतिं कामयमाना जाया सुवासाः भूत्वा, मलिनवासादिकं परित्यज्य सुवासाः भूत्वा पत्ये स्वात्मानं विवृणुते। का विवृणुते? जाया विवृणुते। जाया एव विवृणुते, जाया पत्ये एव विवृणुते। एवमस्ति तत्र। एवं वाग्विदे स्वात्मानं विवृणुते। तर्हि वाक् विवृणुयाद् आत्मानं मह्यं वाक् आत्मानम् इत्युक्ते वाचं स्वयमेव सा विवृणुयात् इति यदि इच्छा मम स्यात् तर्हि व्याकरणम् अध्येयम्। उतो त्वस्मै तन्वं विसस्रे, तनुं विवृणुते, जायेव पत्ये उशती सुवासाः, तद्यथा जाया इव पत्ये कामयमाना सुवासाः स्वम् आत्मानं विवृणुते। एवं वाग्विदे स्वात्मानं विवृणुते, वाङ्नः विवृणुयादात्मानमित्यध्येयं व्याकरणम्। ततः परं सक्तुमिव प्रतीकं सम्पूर्णमन्त्रः। सक्तुमिव तितौ न पुनन्तो यत्र धीरा मनसा वाचम् अक्रत, अत्रा सखाय सख्यानि जानते, भद्रैषां लक्ष्मीर्निहिताधिवाची इति अस्ति मन्त्रः। मन्त्रस्य अयमर्थः, तत्र सक्तुः इति एकः पदार्थः, तत्र पिष्टम् इति वयं वदामः। एवं तण्डुलस्य तत्र चूर्णं विद्यते किल, तेन सक्तुः इति, सक्तून् पिब इति आगच्छति किल, तत् कदाचित् कठिनं भवेत्। तत् वयम् अस्माकं गृहेषु सर्वे किं कुर्वन्ति इत्युक्ते, तितौः इति चालिनी विद्यते, चालिन्या तस्य शोधनं कुर्वन्ति। एवं शोधनकरणेन शुद्धः सक्तुः, शुद्धाः सक्तवः अधः पतेयुः, अशुद्धाः कठिनभागाः अथवा अनिष्टाः यदि केचन पदार्थाः भवेयुः ते सर्वेपि चालिन्यामेव तिष्ठेयुः। एवञ्च चालिन्या सक्तुशोधनं वयं कुर्मः। तद्वत् व्याकरणेन ये वाचः शुद्धिं कृतवन्तः तेषां सर्वेपि मित्राणि भवेयुः, तेषां वाचि लक्ष्मीः अस्ति इति विवृणोति अयं मन्त्रः। सक्तुमिव तितौ न पुनन्तो यत्र धीराः मनसा वाचमक्रत, अत्रा सखाय सख्यानि जानते, भद्रैषां लक्ष्मीर्निहिताधिवाची। सक्तुः नाम कः? सचतेः सक्तुः भवति। सक्तुः इति शब्दः सचतेः इति सच् धातुः इति एकः, षच् समवाये समवायार्थकः एकः धातुः। तस्मात् सचतेः नाम सच् धातोः सक्तुः इति शब्दः निष्पन्नः। सचतेः कः अर्थः? दुर्धावः भवति। धावः धावनः नाम धावनं नाम शोधनं। दुर्धावः नाम सक्तोः तत्र शोधनम् अतीव कठिनं भवति, अतः एव सः सक्तुः इति उच्यते। किमर्थं सक्तुः इत्युक्ते तण्डुलपिष्टं किमर्थं सक्तुः इति उच्यते इति पृष्टे सः दुर्धावः भवति इति कारणात् सक्तुः। सः पुनः पुनः चूर्णीकरणेन अपि पुनः पुनः सः कठिनः भवेत्, अतः दुर्धावः भवति। अयं सक्तुशब्दस्य इदम् एकं विवरणम्। अथवा कसतेः, इदानीं कस् धातुः, कस् नाम विकसितः इत्युक्ते यदा तण्डुलाः सन्ति तदानीं ते यथा कथञ्चित् तथैव भवेयुः,
परन्तु यदा तान् तत्र चूर्णीकुर्मः तदानीं ते एव तण्डुलाः विकसिताः भवन्ति किल, अतः विकसितः भवति कसितः भवति इति कारणात् सक्तुः, कस् धातोः सक्तुः इति शब्दः निष्पन्नः इति द्वितीयं विवरणं। कसतेः इत्युक्ते कस् धातोः इत्यर्थः, कसतेः सक्तुः इति शब्दः निष्पन्नः। ननु कस् धातोः यदि निष्पन्नः तर्हि कस्तुः इति किल भवेत्, किमर्थं सक्तुः इति भवति इति पृच्छति। विपरीताद् वर्ण वैपरीत्यं जातम्, एवञ्च कस्तुः इति वक्तव्ये सक्तुः इति जातम् इति वदति। कसतेः वा विपरीतात्, किमर्थं कस् धातोः सक्तुः इत्युक्ते कः अर्थः, विकसितः भवति। तत्र सक्तु पिष्टं चूर्णं विद्यते सदा विकसितं भवति भवतु। एवञ्च सक्तु शब्दस्य अर्थः विवृतः। तितौ इति, तितौ शब्दस्य कः अर्थः, परिपवनं। परिपवनं न चालिनी, परिपवनम् इति चालिन्याः नाम। एवञ्च चालिनी एव तितौ इति उच्यते। तितौ परिपवनं चालिनी इति एतत् सर्वं समानार्थकम्। नु तितौ इति, तितौ पुमान् इति पुल्लिङ्गशब्दः किल इति पृष्टे अत्र भाष्यकारः नपुंसकलिङ्गेन प्रयुङ्क्ते, एवञ्च तदपि लिङ्गं विद्यते इति ज्ञेयं भवतु। तस्य चालिन्याः तितौ इति किमर्थं नाम इति पृच्छति। वयं जानीमः तितौ परिपवनम् इति चालिनी विद्यते किल, तत्तावत् विस्तृतं भवेत्, किञ्च तत्र छिद्राणि भवेयुः, अतः ततं नाम विस्तारः। ततवत् इत्युक्ते विस्तारयुक्तं विद्यते, चालिनी कथं इत्युक्ते विस्तृतं विद्यते इति कारणात् ततवत्, ततं नाम विस्तृतं नाम विस्तारः। ततवत् इत्युक्ते विस्तारविशिष्टम् इति कारणात् तस्य तितौ इति नाम आगतम्। ततवत् यतः ततवत्, यतः तत विशिष्टम्, अतः तितौ इति तस्य नाम इति इदम् एकं विवरणम्। तुन्नवद्वा अथवा किं तत्र किम् अतीव तत्र छिद्रादिकं विद्यते, अगाधः अस्ति इति कारणात् तस्य किं नाम तितौ इति नाम। तुन्नवद्वा छिद्रादिविशिष्टं विद्यते, तुन्नवत् छिद्रादिविशिष्टं विद्यते इति कारणात् यत् तुन्नवत् तत् तितौ इति उच्यते। ततवत् वा तुन्नवद्वा तितौ इति उच्यते। तितौ नाम परिपवनम्, एकस्य पदस्य अर्थः वर्णितः। धीराः इति, धीराः नाम के धैर्ययुक्ताः वा, न, धीराः नाम ध्यानवन्तः। ध्यानवन्तः नाम जै चिन्तायाम् इत्युक्ते चिन्तायुक्ताः। चिन्तायुक्ताः इत्युक्ते सर्वं चिन्तयितुं प्रभवन्ति इत्यर्थः। के ते वैयाकरणाः इति किमर्थम् इत्युक्ते शास्त्रम् अधीत्य सर्वं चिन्तयितुं एते प्रभवन्ति, अतः अत्र धीराः ध्यानवन्तः वैयाकरणाः। मनसा वाचम् अक्रत इति, एते धीराः अत्र निर्दिष्टधीराः कथं सन्ति, कुत्र, सक्तुमिव तितौ न पुनन्तो यत्र धीरा मनसा वाचमक्रत। अत्र धीराः कथं सन्ति इत्युक्ते मनसा वाचम् अक्रत, ये मनसा वाचम् अक्रत ते एव अत्र धीराः। मनस् इत्युक्ते अत्र ज्ञानम् उच्यते, वाचम् इत्युक्ते वाक्, अक्रत नाम अकृशत। तर्हि प्रज्ञानेन वाचं ये कृष्टवन्तः आकृष्टवन्तः ते एव अत्र धीराः। एवञ्च प्रज्ञानेन वाचं के कृष्टवन्तः इति विचारे वैयाकरणाः एव। वैयाकरणानां व्याकरणशास्त्रस्य विषयः कः, शब्दः एव। एवञ्च शब्दस्य बहुभिः प्रकारैः कर्षणं कृतवन्तः, आकर्षणं कृतवन्तः एते। अतः वाचम् अकृशत, वाक्क्षेत्रम् इति विद्यते, तत्र कर्षणं कृतवन्तः बहुवारं एते। अतः प्रज्ञानेन वाचं ये अकृशत
ते धीराः अत्र ध्यानवन्तः वैयाकरणाः। एवं पृथक् पृथक् अर्थवर्णनं कृतम्। अत्र सखायः सख्यानि जानते, अत्र नाम अत्र, सखायः नाम मित्राणि, सन्तः सख्यानि जानते सायुज्यानि जानते। अत्र तावत् सर्वेषाम् ऐक्यं भवति। अत्र सखायः सख्यानि जानते सायुज्यानि जानते, सायुज्यम् अवगच्छन्ति। अत्र नाम कुत्र, अत्र इति उक्तम्, अत्र नाम कुत्र, क्व य एषः दुर्गः मार्गः एकगम्यः वाग्विषयः। अत्र इत्यस्य अर्थः तत्र नास्ति। सक्तुमिव तितौ न पुनन्तो यत्र धीरा मनसा वाचमक्रत अत्र सखाय सख्यान् जानते, तावदेव अस्ति। अत्र इति शब्दस्य कः अर्थः इत्युक्ते तत् विवृणोति। यः एषः दुर्गः मार्गः, अन्यैः गन्तुम् अशक्यः यः मार्गः विद्यते, यः प्रकारः विद्यते, स एव अत्र इति अत्र शब्दवाच्यः। सः कः, एकगम्यः वाग्विषयः। अतः तत्र वाग्विषयः यः अस्ति स एव मार्गः। के पुनस्ते अत्र सखायः, सखायः सखायः इति तत्र सखायः इति के निर्दिष्टाः, वैयाकरणाः एव। एवञ्च वाग्विषये वैयाकरणाः सायुज्यं प्राप्नुवन्ति इति अर्थः। किं तत् वाग्विषयः नाम कः इत्युक्ते व्याकरणशास्त्रे, व्याकरणशास्त्रे एते वैयाकरणाः किं सायुज्यं प्राप्तवन्तः। कुत एतत्, किमर्थम् अत्र वैयाकरणाः एव अत्र धीराः इति शब्देन वैयाकरणाः एव उच्यन्ते इति कथं त्वया उच्यते इत्युक्ते वदति, येषां वाचि भद्रा लक्ष्मीः निहिताधिवाची, भद्रैषां लक्ष्मीः निहिताधिवाची इति विद्यते। एवञ्च येषां तत्र वाचि भद्रा लक्ष्मीः निहिता विद्यते, ते एव अत्र ग्राह्याः, सखायः इति शब्देन ग्राह्याः। येषां वाचि लक्ष्मीः अस्ति इति पृष्टे वैयाकरणानां वाचि एव लक्ष्मीः निहिता विद्यते। येषां वाचि भद्रा लक्ष्मीः निहिता भवति, लक्ष्मीः इति नाम लक्ष्मीः लक्षणात् लक्ष्मीः भासनात् परिवृढा भवति, सक्तुमिव इत्युक्ते पिण्डीभूतः अयमर्थः भवति। तत्र वैयाकरणाः किं कुर्वन्ति, सक्तुमिव तितौ न सक्तुमिव पुनन्तः। यथा वा लोके स्त्रीजनाः चालिन्या सक्तून् परिष्कुर्वन्ति, तद्वत् ये जनाः वाचः परिष्कारं कृतवन्तः ते, के ते जनाः इति पृष्टे वैयाकरणाः एव। वैयाकरणाः एव तितौ सदृशव्याकरणशास्त्रेण सक्तु सदृशशब्दान् तत्र पुनन्तः सन्ति। पुनन्ति नाम शुद्धान् कुर्वन्ति। इदानीं लोके प्रयुज्यमानाः शब्दाः मिश्रिताः सन्ति, शुद्धाः अशुद्धाः इति मिश्रिताः सन्ति। तेषां मध्ये अशुद्धेभ्यः शुद्धान् शब्दान् तावत् एते पृथक् कुर्वन्ति। तर्हि सक्तुमिव तितौ न पुनन्तः इति अनेन कः उच्यते, वैयाकरणाः एव उच्यन्ते। यत्र धीराः मनसा अक्रत इत्युक्ते तत्र धीराः ध्यानवन्तः चिन्तयितुं शक्नुवन्ति, वैयाकरणाः अपि चिन्तयितुं शक्नुवन्ति। मनसा इत्युक्ते प्रज्ञानेन वाचम् अक्रत, वाचम् अकृषत। किम् अत्र चालिन्या यदा वयं सक्तून् तत्र प्रक्षिप्य चालनं कुर्मः तदानीम् अधोभागे शुद्धसक्तवः आगच्छन्ति किल, तद्वत् असाधुशब्देभ्यः साधुशब्दान् अकृषत, पृथक् कृतवन्तः। के ते वैयाकरणाः एव। तर्हि अत्र इत्युक्ते अस्मिन् व्याकरणशास्त्रे सख्याः सख्यानि जानते। किं कारणं, येषां वाचि एव लक्ष्मीः निहिता अस्ति। अतः एवं यदि अस्माकमपि वाचि लक्ष्मीः निहिता स्यात् तर्हि अस्माभिः किं कर्तव्यं, व्याकरणाध्ययनं कर्तव्यं। सक्तुमिव तितौ न इत्येवं बहु अस्ति। एतावता वर्णनं कृतं। तदनन्तरं सारस्वतीम् इति प्रतीकान्तरं सम्पूर्णमन्त्रः एवमस्ति। याज्ञिकाः पठन्ति आहिताग्निरपशब्दं प्रयुज्य
प्रायश्चित्तीयां सारस्वतीम् इष्टिं निर्वपेत् इति अस्ति। इदानीं सः व्याकरणम् अनधीत्य ऋत्विक् भवति, आहिताग्निः भवति, अज्ञाधानं कृतवान्। यः अज्ञाधानं कृतवान् सः आहिताग्निः इति उच्यते। आहिताग्निः यागेषु अपशब्दप्रयोगं न कुर्यात्। यदि कदाचित् अनवधानेन इत्युक्ते अयम् अपशब्दः इति न जानाति, अतः अपशब्दज्ञान अभावकारणात् अपशब्दं प्रयुक्तवान्। तदनन्तरमेव कोऽपि उक्तवान् अयम् अपशब्दः इति, तदनन्तरम् अपशब्दः मया प्रयुक्तः इति तदनन्तरं जानाति। अथवा अयम् अपशब्दः इति जानाति, तथापि अनवधानेन हेतुना अपशब्दं प्रयुक्तवान्। तथा यदि यागे अपशब्दप्रयोगः कृतः तर्हि किं कर्तव्यं? सारस्वती इष्टिः इति काचन इष्टिः प्रायश्चित्तत्वेन निर्वर्तनीया। तर्हि प्रायश्चित्तं मम न स्यात्, प्रायश्चित्त इष्टिम् अहं न कुर्याम् इति यदि तव इच्छा स्यात् तर्हि व्याकरणाध्ययनं कुरु। किं व्याकरणाध्ययनेन एव वयं ज्ञातुं न केवलं साधुशब्दान् अपशब्दानपि ज्ञातुं शक्नुमः। व्याकरणाध्ययनेन अपशब्दज्ञानेन एते अपशब्दाः इति ज्ञाताः इति कारणात् यागे तेषां प्रयोगं न कुर्वीत अयं, तेन प्रायश्चित्तं नार्हति, प्रायश्चित्तीयः न भवेत्। अतः सारस्वती इष्टिः कर्तव्यत्वेन तद्विषये न आपतति। अतः प्रायश्चित्तीयः मा भूम इति अध्येयं व्याकरणं। याज्ञिकाः पठन्ति इत्युक्ते तत्र यज्ञप्रकरणे विद्यमानमन्त्राः इत्येव अर्थः। याज्ञिकाः पठन्ति आहिताग्निरपशब्दं प्रयुज्य प्रायश्चित्तीयां सारस्वतीमिष्टिं निर्वपेत्, प्रायश्चित्तीयाः मा भूम इति अध्येयं व्याकरणं। एवञ्च व्याकरणाध्ययनेन तत्र प्रायश्चित्तीयत्व परिहारः भवति, प्रायश्चित्तभाग् न भवेत् इति। दशम्यां पुत्रस्य अन्यत् याज्ञिकाः पठन्ति तत्रैव अस्ति किं दशम उत्तरकालं पुत्रस्य जातस्य नाम विदध्यात् घोषवदादि अंतरंतस्थम अवृद्धम त्रिपुरुषानूकम अनरिप्रतिष्ठितं तद्धि प्रतिष्ठिततमं भवति द्व्यक्षरं चतुरक्षरं वा नाम कृतं कुर्यात् न तद्धितं। तस्मिन् प्रकरणे अस्ति यः व्याकरणम् अध्येतुं नेच्छति, साक्षात् वेदं पठित्वा श्रौतादिकं पठित्वा यज्ञं कर्तुमहम् इच्छामि इति तादृशत्वरा विद्यते तं प्रति वदति न बहुत्र याज्ञिकानामपि बहुत्र व्याकरणशास्त्रस्य आवश्यकता अस्ति इति वदति। दशम्युत्तरकालं पुत्रः जातः, जातस्य पुत्रस्य दशम्युत्तरकालम् इत्युक्ते दशमदिन अनन्तरम् एकादश दिने नाम विदध्यात्, नामकरणं कुर्यात्। नाम कथम् अस्ति इत्युक्ते घोषवदादि, नाम्नः आदिः वर्णः घोषः स्यात्, घोषवदादि इति। हषः संवाराः नादाः घोषाश्च इति उक्तम्। एवञ्च एते हकारः यवरट् लन् इति अन्तस्थाः एते पञ्च। तदनन्तरं वर्गीयानां मध्ये पञ्चमाः चतुर्थाः तृतीयाः न्यमगणनं झभन्यगणदश् जबगणदश् मिलित्वा 21 वर्णाः घोषाः, हषः संवाराः नादाः घोषाश्च इति उक्तम्। अतः घोषवदादि नाम्नः आदौ तावत् घोषवर्णः स्यात् इत्युक्ते घोषः नाम कः इति ज्ञानं स्यात्। घोषज्ञानं कदा भवति? व्याकरणाध्ययनेनैव भवति। अतः तदर्थं व्याकरणम् अध्येयम्। अन्तरन्तस्थं नाम्नः मध्ये अन्तस्थवर्णः स्यात् इति वदति। अन्तः नाम यणोन्तस्थाः यवरट् लन् इति एते अन्तस्थाः, एतेषु अन्यतमः कश्चन स्यात् इति वदति। कः ज्ञातुं प्रभवति? वैयाकरणः एव किल। अन्तरन्तस्थं, तदनन्तरं त्रिपुरुषानूकम्, अस्माकं पूर्वजानां त्रयाणां मध्ये अन्यतमं स्यात् नाम अनरिप्रतिष्ठितं, तत् नाम अरेः नाम न स्यात्, वैरिनाम न स्यात्, शत्रुनाम न स्यात्। अनरिप्रतिष्ठितं तद्धि प्रतिष्ठिततमं भवति। एवं यदि नाम करोति तर्हि तदेव नाम प्रतिष्ठिततमं भवेत्। द्व्यक्षरं चतुरक्षरं वा नाम
तत्र पुंसां विषये नाम द्व्यक्षरं तस्मिन् नाम्नि तत्र द्वौ अज्वर्णौ स्याताम् अथवा चत्वारः अज्वर्णाः स्युः द्व्यक्षरं चतुरक्षरं वा नाम कृतं कुर्यात् न तद्धितं तच्च नाम कृदन्तं स्यात् तद्धितान्तं न स्यात्। पश्यतु अत्र कृदन्तं नाम कृत्प्रत्ययाः नाम के इति ज्ञानं केन भवति? व्याकरण अध्ययनेनैव भवति। तद्धितः न स्यात् इत्युक्ते के तद्धिताः इति ज्ञानं कथं भवति? व्याकरणेनैव भवति। एवञ्च न च अन्तरेण व्याकरणं कृतः तद्धिताः वा शक्याः विज्ञातुं। व्याकरणम् अन्तरेण कृतः तद्धिताः वा विज्ञातुं न शक्याः। अतः स्वपुत्रस्य यज्ञपर्यन्तं न। प्रथमं तावत् जातपुत्रः कृष्णकेशः अग्नेन आदधीत इति विद्यते। एवञ्च अग्न्याधानं कर्तुमपि तत्र पुत्रः जातः स्यात्, जातस्य पुत्रस्य नामकरणं कुर्यात्। तस्मिन् सन्दर्भे एव व्याकरणशास्त्रस्य आवश्यकता आगता इति वदति। दशम्यां पुत्रस्य एवञ्च एतदर्थं व्याकरणम् आवश्यकम्। अतः व्याकरणाध्ययनं कुरु, व्याकरणाध्ययनस्य एतदेव फलम् इति। सुदेवो असि वरुण यस्य ते सप्तसिन्धवः अनुक्षरन्ति काकुदं सूर्म्यं सुषिरामिव इति इदम् अन्तिमं प्रयोजनम् उच्यते। तदनन्तरं पठामः। श्रीगुरुभ्यो नमः।